श्रीविष्णु विंशति नामस्तोत्रम्। श्रीभगवानुवाच। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमम्। विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं। विश्वरूपं वामदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम्। अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधस्य शतस्य। अनन्तं कृष्णगोपालं जनतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च। कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च। सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपेन्नित्यं सर्वपापैः प्रमुच्यते इति श्रीकृष्णार्जुनसंवादे श्रीविष्णोरष्टाविंशति नामस्तोत्रं सम्पूर्णम्। चरित।